क्षत्रियो अरते विष्णवो नमो नमः क्षत्रिभ्यः संगृहेत्रिभ्यो नमो नमो महद्भ्यो अर्वके विष्णवो नमः नमस्तक्षभ्यो रथकारे विष्णवो नमो नमः कुलालेभ्यः कर्मारे विष्णवो नमो नमो निगादेभ्यः पुञ्जिष्ठेभ्यो नमो नमः स्वनिभ्यो मृगयो विष्णवो नमो नमः स्वभ्यः स्वपतिभ्यो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च विक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय च कुमते च नमो हृष्वाय च वामनाय च नमो ब्रियते च वरिखीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः सिभ्याय च सिभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्विप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगर्भाय च नमो जघन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुखेनाय च सुरथाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्धुर्याय च हनन्याय च नमो धिष्णवे च प्रमिषाय च नमो निघङ्गिणे च खुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वक्याय च नमो वेद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो दिक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतर